अथापि नोपसज्जेत स्त्रीषु स्त्रैणेषु चार्थवित् विषयेन्द्रियसंयोगान् मनः क्षुभ्यति नान्यथा। अदृष्टादश्रुताद्भावान् न भाव उपजायते असंप्रयुञ्जतः प्राणान् शाम्यति स्तिमितं मनः। अथापि नोपसज्जेत स्त्रीषु स्त्रैणेषु चार्थवित् विषयेन्द्रियसंयोगान् मनः क्षुभ्यति नान्यथा। अदृष्टादश्रुताद्भावान् न भाव उपजायते असंप्रयुञ्जतः प्राणान् शाम्यति स्तिमितं मनः। अथापि नोपसज्जेत स्त्रीषु स्त्रैणेषु चार्थवित् विषयेन्द्रियसंयोगान् मनः क्षुभ्यति नान्यथा। अदृष्टादश्रुताद्भावान् न भाव उपजायते असंप्रयुञ्जतः प्राणान् शाम्यति स्तिमितं मनः। अथापि नोपसज्जेत स्त्रीषु स्त्रैणेषु चार्थवित् विषयेन्द्रियसंयोगान् मनः क्षुभ्यति नान्यथा। अदृष्टादश्रुताद्भावान् न भाव उपजायते असंप्रयुञ्जतः प्राणान् शाम्यति स्तिमितं मनः। अथापि नोपसज्जेत स्त्रीषु स्त्रैणेषु चार्थवित् विषयेन्द्रियसंयोगान् मनः क्षुभ्यति नान्यथा। अदृष्टादश्रुताद्भावान् न भाव उपजायते असंप्रयुञ्जतः प्राणान् शाम्यति स्तिमितं मनः। अथापि नोपसज्जेत स्त्रीषु स्त्रैणेषु चार्थवित् विषयेन्द्रियसंयोगान् मनः क्षुभ्यति नान्यथा। अदृष्टादश्रुताद्भावान् न भाव उपजायते असंप्रयुञ्जतः प्राणान् शाम्यति स्तिमितं मनः। अथापि नोपसज्जेत स्त्रीषु स्त्रैणेषु चार्थवित् विषयेन्द्रियसंयोगान् मनः क्षुभ्यति नान्यथा। अदृष्टादश्रुताद्भावान् न भाव उपजायते असंप्रयुञ्जतः प्राणान् शाम्यति स्तिमितं मनः। अथापि नोपसज्जेत स्त्रीषु स्त्रैणेषु चार्थवित् विषयेन्द्रियसंयोगान् मनः क्षुभ्यति नान्यथा। अदृष्टादश्रुताद्भावान् न भाव उपजायते असंप्रयुञ्जतः प्राणान् शाम्यति स्तिमितं मनः। अथापि नोपसज्जेत स्त्रीषु स्त्रैणेषु चार्थवित् विषयेन्द्रियसंयोगान् मनः क्षुभ्यति नान्यथा। अदृष्टादश्रुताद्भावान् न भाव उपजायते असंप्रयुञ्जतः प्राणान् शाम्यति स्तिमितं मनः। अथापि नोपसज्जेत स्त्रीषु स्त्रैणेषु चार्थवित् विषयेन्द्रियसंयोगान् मनः क्षुभ्यति नान्यथा। अदृष्टादश्रुताद्भावान् न भाव उपजायते असंप्रयुञ्जतः प्राणान् शाम्यति स्तिमितं मनः। अथापि नोपसज्जेत स्त्रीषु स्त्रैणेषु चार्थवित् विषयेन्द्रियसंयोगान् मनः क्षुभ्यति नान्यथा। अदृष्टादश्रुताद्भावान् न भाव उपजायते। असम्प्रयुञ्जतः प्राणान् शाम्यति स्तिमितं मनः। अथापि नोपसज्जेत स्त्रीषु स्त्रैणेषु चार्थवित्। विषयेन्द्रियसंयोगान् मनः क्षुभ्यति नान्यथा। अदृष्टादश्रुताद्भावान् न भाव उपजायते। असम्प्रयुञ्जतः प्राणान् शाम्यति स्तिमितं मनः। अथापि नोपसज्जेत स्त्रीषु स्त्रैणेषु चार्थवित्। विषयेन्द्रियसंयोगान् मनः क्षुभ्यति नान्यथा। अदृष्टादश्रुताद्भावान् न भाव उपजायते। असम्प्रयुञ्जतः प्राणान् शाम्यति स्तिमितं मनः। अथापि नोपसज्जेत स्त्रीषु स्त्रैणेषु चार्थवित्। विषयेन्द्रियसंयोगान् मनः क्षुभ्यति नान्यथा। अदृष्टादश्रुताद्भावान् न भाव उपजायते। असम्प्रयुञ्जतः प्राणान् शाम्यति स्तिमितं मनः। अथापि नोपसज्जेत स्त्रीषु स्त्रैणेषु चार्थवित्। विषयेन्द्रियसंयोगान् मनः क्षुभ्यति नान्यथा। अदृष्टादश्रुताद्भावान् न भाव उपजायते। असम्प्रयुञ्जतः प्राणान् शाम्यति स्तिमितं मनः। अथापि नोपसज्जेत स्त्रीषु स्त्रैणेषु चार्थवित्। विषयेन्द्रियसंयोगान् मनः क्षुभ्यति नान्यथा। अदृष्टादश्रुताद्भावान् न भाव उपजायते। असम्प्रयुञ्जतः प्राणान् शाम्यति स्तिमितं मनः। अथापि नोपसज्जेत स्त्रीषु स्त्रैणेषु चार्थवित्। विषयेन्द्रियसंयोगान् मनः क्षुभ्यति नान्यथा। अदृष्टादश्रुताद्भावान् न भाव उपजायते। असम्प्रयुञ्जतः प्राणान् शाम्यति स्तिमितं मनः। अथापि नोपसज्जेत स्त्रीषु स्त्रैणेषु चार्थवित्। विषयेन्द्रियसंयोगान् मनः क्षुभ्यति नान्यथा। अदृष्टादश्रुताद्भावान् न भाव उपजायते। असम्प्रयुञ्जतः प्राणान् शाम्यति स्तिमितं मनः। अथापि नोपसज्जेत स्त्रीषु स्त्रैणेषु चार्थवित्। विषयेन्द्रियसंयोगान् मनः क्षुभ्यति नान्यथा। अदृष्टादश्रुताद्भावान् न भाव उपजायते। असम्प्रयुञ्जतः प्राणान् शाम्यति स्तिमितं मनः। अथापि नोपसज्जेत स्त्रीषु स्त्रैणेषु चार्थवित्। विषयेन्द्रियसंयोगान् मनः क्षुभ्यति नान्यथा। अदृष्टादश्रुताद्भावान् न भाव उपजायते। असम्प्रयुञ्जतः प्राणान् शाम्यति स्तिमितं मनः। अथापि नोपसज्जेत स्त्रीषु स्त्रैणेषु चार्थवित्। विषयेन्द्रियसंयोगान् मनः क्षुभ्यति नान्यथा। अदृष्टादश्रुताद्भावान् न भाव उपजायते। असम्प्रयुञ्जतः प्राणान् शाम्यति स्तिमितं मनः।